सिन्दूरारुणरक्ताङ्गः कर्णान्तायतलोचनः सहस्रकिरणश्रीमान् सप्ताश्वकृतवाहनः गभस्तिमाली भगवान् शिवपूजापरायणः करोतु मे महाशान्तिं ग्रहपीडां व्यपोहतु जगदाप्यायन करो ह्यमृताधारशीतलः सोमः सौम्येन भावेन ग्रहपीडां व्यपोहतु पद्मरागनिभानेन देहेन पिङ्गललोचनः अंगारकः शिवे भक्तो रुद्रार्चनपरायण रुद्रसद्भावसम्पन्नो रुद्रध्यानेकमनसः ग्रहपीडाभयं सर्वं विनाशयतु मे सदा कुङ्कुमच्छविदेह चारुद्युत्करतः सदा शिवभक्तो बुधः श्रीमान् ग्रहपीडां व्यपोहतु धातु चामीकरछाय सर्वज्ञानकृतालयः बृहस्पति सदा कलमीशानार्चनतत्परः सोऽपि मे शान्तचित्तेन परमेण समाहितः ग्रहपीडां विनिर्जित्य करोतु विजयं सदा हिमकुन्देन्दुतुल्याभ सुरदैत्येन्द्रपूजितः शुक्रः शिवार्चनरतो ग्रहपीडां व्यपोहतु भिन्नाञ्जनचयच्छाय सरक्तनयनद्युति शनैश्चरः शिवे भक्तो ग्रहपीडां व्यपोहतु नीलाञ्जननिभ श्रीमान् सेहिकेयो महाबलः शिवपूजा परो राहु ग्रहपीडां व्यपोहतु धूम्राकारो ग्रहकेतुरेशान्यां दिशि संस्थितः वर्तुलोऽतीव विस्तीर्णलोचनैश्च विभीषण पलाशधूम्रसङ्काशो ग्रहपीडापकारकः घोरदंष्ट्राकरालश्च करोतु विजयं मम खड्गखेटकहस्तश्च वरेण्यो वरदः शुभः शिवभक्तश्चाग्रजन्मा ग्रहपीडां व्यपोहतु एते ग्रहा महात्मानो महेशार्चनभाविताः शान्तिं कुर्वन्तु मे ऋश्चाः सदा कालं हितैषिणः इति नवग्रहपीडाहरस्तोत्रं सम्पूर्णम्।